कल्याणमहोत्सवघटः ततः सीतां समानीय सर्वाभरणभूषितां समक्षमग्ने संस्थाप्य राघवाभिमुखे तथा अब्रवीत् जनको राजा कौसल्यानन्दवर्धनम् इयं सीता मम सुता सहधर्मचरी तव प्रतीच्य चैनां भद्रन्ते पाणिं गृह्णीष्व पाणिना पतिव्रता महाभागा चाये वानुगता सदा इत्युक्ता प्राचिपद्राज मन्त्रपोतं जलं तदा साधु साध्विति देवानां ऋषीणां वदतां तदा देवदुन्दुभि निर्जोषः पुष्पवर्णो महानभूत् एवं दत्वा तदा सीतं मन्त्रोदकपुरस्कृतम् अब्रवीत् जनको राजा हर्षेणापि परिप्लुतः लक्ष्मण आगच्छ भद्रं ते ऊर्मिळा मुजिता मया प्रतीच्य पाणिं गृह्णीष्व मा भूत्कालस्य पर्ययः तमेव मुक्ता जनको भरतं चाभ्यभाषित गृहाण पाणिं माण्डव्या पाणिना रघुनन्दन शत्रुघ्नं चापि धर्मात्मा अब्रवीत् जनकेश्वरः श्रुतकीर्या महाबाहो पाणिं गृह्णीष्व पाणिना सर्वे भवन्त सर्वे भवन्तः सौम्या च सर्वे सुचरितव्रताः पत्नीभिः सन्तु काकुत्स्था मा भूत्कालस्य वर्ययः जनकस्य वचः श्रुत्वा पाणिन् पाणिभिरस्पृशन् चत्वारस्ते चतुर्षूणां वसिष्ठस्य मते स्थिताः अग्निं प्रदर्शिनी कृत्वा वेदीं राजानमेव च ऋषिं सेव महात्मना स भार्या रघुसत्मा यथोक्तेन तदा चक्रुर्विवाहं विधिपूर्वकं काकुत्स्थै च गृहेषु ललितेषु च पाणिषु पुष्पवृष्टिर्महत्यासि दन्तरिक्षात्सु भास्वरा दिव्यदुन्दुभि निर्जोषैः गीतवादित्रनिस्वनैः ननुतश्चाप्सरसङ्घा गन्धर्वाश्च जुगुक्कलं विवाहे रघुमुख्यानं तदद्भुतमदृश्यत ईदृशे वर्तमाने तु तूर्याद्गुष्टनिनादिते त्रिरग्निं ते परिक्रम्य ऊहुर्भार्या महोजसः अथोपकार्यं जग्मुस्ते स भार्या रघुनन्दनाः राजाप्यनु ययौ पश्यन् सर्षिसङ्घसबान्धवः इत्यार्षे श्रीमद् रामायणे आदिकाव्ये चतुर्थं बालकाण्डे त्रिसप्ततितमः एवमेतत् प्रावृत्तमाख्यानं भद्रमस्तु वः प्रव्याहतविश्रब्धं बलं विष्णोः प्रवर्तितां बलं विष्णोः प्रवर्धतां बलं विष्णोः प्रवर्धतां लाभस्तेषां जयस्तेषां कुतस्तेषां पराभवः एषमिन्दीवरस्यामो हृदये सुप्रतिष्ठितः काले वर्षति पर्जन्यः पृथ्वी सस्यशालिनी देशोऽयं क्षोभरहितो ब्राह्मणाः सन्तु निर्भयाः कावेरी वर्धतां काले काले वर्षति वासवः श्रीरङ्गनाथो जयतु श्रीरङ्गश्रीश्च वर्धतां स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु मंगलं कौसलेन्द्राय महनीय गुणात्मने चक्रवर्ती तनूजाय सार्वभौमाय मंगलम वेद वेदांत वेद्याय मेघश्यामलमूर्तये पुंसां मोहन रूपाय पुण्यश्लोकाय मंगलम विश्वामित्रांतरंगाय मिथिलानगरीपतेः भाग्यानां परिपाकाय भव्यरूपाय मंगलम पितृभक्ताय भातृभिसासीतया नंदिताखिल लोकाय रामभद्राय मंगलम त्यक्तसाकेतवासाय चित्रकूटविहारिणे सेव्याय सर्वयमीनां धीरोदात्राय मंगलम सौमित्रिणा च जानक्या चापबाणासिधारिणे संसेव्या सदा भक्तिने स्वामिने मम मंगलम दंडकारण्यवासाय खंडिताम्रशत्रवे कृतराजाय भक्ताय मुक्तिदायास्तमंगलम सादरं शबरीदत्तफलमूलाभिलाषिणे सौलभ्य परिपूर्णाय सत्वोद्रिक्ताय मंगलम हनुमसमवेताय हरिसाभीष्टदायिने वालिप्रमदनायास्तु महाधीराय मंगलम श्रीमते रघुवीराय सेतुलंघितसिन्धवे जितराष्ट्रराजाय रणधीराय मंगलम आसाद्यनगरं दिव्यामभिषिक्ताय सीतया राजाधिराजराजाय रामभद्राय मंगलम मंगलाशासनपरैः पदाचार्य पुरोगमैः सर्वैश्च पूर्वैराचार्यैः सत्कृतायास्तु मंगलम्।